अथ उत्तरपीठिका श्रीललिता सहस्रनाम पठनफलश्रुतिः इत्येतं नाम साहस्रं कथितं ते घटोद्भव रहस्यानां रहस्यं च ललिता प्रीतिदायकम् अनेन सदृशं स्तोत्रं न भूतं न भविष्यति सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनम् सर्वापमृत्युशमनं कालमृत्युनिवारणम् सर्वज्वरार्तिशमनं दीर्घायुष्यप्रदायकम् पुत्रप्रदम् अपुत्राणां पुरुषार्थप्रदायकम् इदं विशेषात् श्रीदेव्या स्तोत्रं प्रीतिविधायकम् जपे नित्यं प्रयत्नेन ललितोपास्ति तत्परः प्रातः स्नात्वा विधानेन सन्ध्याकर्म समाप्य च पूजागृहं ततो गत्वा चक्रराजं समर्चयेत् विद्यां जपेत् सहस्रं वा त्रिशतं शतमेव वा रहस्यनाम साहस्रमिदं पश्चात् पठेन्नरः जन्म मध्ये सकृच्चापि य एतत्पठते सुधी तस्य पुण्यफलं वक्ष्ये शृणुत्वं कुम्भसम्भव गङ्गादिसर्वतीर्थेषु यस्नायात् कोटिजन्मसु कोटिलिङ्गप्रतिष्ठां च यः कुर्यादविमुक्तके कुरुक्षेत्रे तु यो दद्यात् कोटिवारं रविग्रहे कोटिं सौवर्णभाराणां श्रोत्रियेषु द्विजन्मसु यः कोटिं हयमेधानाम् आहरेत् गाङ्गरोधसी आचरेत् कूपकोटीर्यो निर्जले मरुभूतले दुर्भिक्षे यः प्रतिदिनं कोटिब्राह्मणभोजनम् श्रद्धया परया कुर्यात् सहस्रपरिवत्सरान् तत्पुण्यकोटिगुणितं भवेत् पुण्यमनुत्तमम् रहस्यनाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात् रहस्यनाम साहस्रे नामैकमपि यः पठेत् तस्य पापानि नश्यन्ति महान्त्यपि न संशयः नित्यकर्माननुष्ठानान् निषिद्धकरणादपि यत्पापं जायते पुंसां तत्सर्वं नश्यति ध्रुवम् बहुनात्र किमुक्तेन शृणुत्वं कुम्भसम्भव अत्रैकनाम्नो या शक्तिः पातकानां निवर्तने तन्निवर्त्यमघं कर्तुं नालं लोकाश्चतुर्दश यस्त्यक्त्वा नाम साहस्रं पापहालिमभीप्सति स हि शीतनिवृत्त्यर्थं हिमशैलं निषेवते भक्तो यः कीर्तये नित्यमिदं नाम सहस्रकम् तस्मै श्रीललितादेवी प्रीताभीष्टं प्रयच्छति अकीर्तयन्निदं स्तोत्रं कथं भक्तो भविष्यति नित्यं संकीर्तनाशक्तः कीर्तयेत् पुण्यवासरे संक्रान्तौ विषुवे चैव स्वजन्मत्रितये यने नवम्यां वा चतुर्दश्यां सितायां शुक्रवासरे कीर्तयें नाम साहस्रं पौर्णमास्यां विशेषतः पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकाम् पञ्चोपचारैः सम्पूज्य पठेन्नाम सहस्रकम् सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यं च विन्दति अयमायुष्करो नाम प्रयोगः कल्पचोदितः ज्वरार्तं शिरसि स्पृष्ट्वा पठेन्नाम सहस्रकम् तत्क्षणात् प्रशमं याति शिरस्तोदो ज्वरोऽपि च सर्वव्याधिनिवृत्त्यर्थं स्पृष्ट्वा भस्म जपेदिदम् तद्भस्मधारणादेव नश्यन्ति व्याधयक्षणात् जलं सम्मन्त्र्य कुम्भस्थं नाम साहस्रतो मुने अभिषिञ्चेत् ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात् सुधासागरमध्यस्थां ध्यात्वा श्रीललिताम्बिकाम् यः पठेन्नाम साहस्रं विषं तस्य विनश्यति वन्ध्यानां पुत्रलाभाय नाम साहस्रमन्त्रितम् नवनीतं प्रदद्यात्तु पुत्रलाभो भवेत् ध्रुवम्
देव्याः पाशेन सम्बद्धामाकृष्टामङ्कुशेन च ध्यात्वा भीष्टां स्त्रियं रात्रौ जपेन्नाम सहस्रकम् आयाति स्वसमीपं सा यद्यप्यन्तः पुरं गता राजाकर्षणकामश्चेद्राजा वसति दिङ्मुखः त्रिरात्रं यः पठेदेतत् श्रीदेवी ध्यानतत्परः स राजा पारवश्येन तुरङ्गं वामतङ्गजम् आरुह्यायाति निकटं दासवत् प्रणिपत्य च तस्मै राज्यं च कोशं च ददात्येव वशं गतः रहस्यनाम साहस्रं यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुह्येल्लोकत्रयं मुने यस्त्विदं नाम साहस्रं सकृत् पठति भक्तिमान् तस्य ये शत्रवस्तेषां निहन्ता शरभेश्वरः यो वा विचारं कुरुते नाम साहस्रपाठके निवर्त्य तत्क्रियां हन्यात्तं वै प्रत्यङ्गिरा स्वयं यो क्रूरदृष्ट्या भीक्षन्ते नाम साहस्रपाठकम् तानन्धान् कुरुते क्षिप्रं स्वयं मार्ताण्डभैरवः धनं यो हरते चोरैर्नाम सहस्रजापिनः यत्र कुत्र स्थितं वापि क्षेत्रपालो निहन्ति तम् विद्यासु कुरुते वारं यो विद्वान्नाम जापिना तस्य वाक्स्तम्भनं सद्यः करोति न कुलेश्वरी यो राजा कुरुते वैरं नाम साहस्रजापिना चतुरङ्गबलं तस्य दण्डिनी संहरेत् स्वयं यः पठेन्नाम साहस्रं षण्मासं भक्तिसंयुतः लक्ष्मीश्चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे मासमेकं प्रतिदिनं त्रिवारं यः पठेन्नरः भारती तस्य जिह्वाग्रे रङ्गे नृत्यति नित्यशः यस्त्वेकवारं पठति पक्षमात्रमत